वने च नमकृत्याय च पत्याय च नमक्काट्याय च नीत्याय च नमक्सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमक्कोट्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेद्याय च विद्युत्याय च नम ईद्रियाय च आतप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः चङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो श्री गणेशाय नमः श्री गणेशाय नमः श्री गणेशाय नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कूल्याय च नमः कार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाड्याय च नमः शिष्याय च पेन्द्याय च नमः सिकत्याय च प्रभात्याय च नमः इन्द्याय च प्रपत्याय च नमः किबुंशिलाय च शयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ट्याय च घृत्याय च नमः तल्प्याय च गेष्ट्याय च नमः काष्ट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पावंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः सूर्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय च विघ्नते च नमः आकिदते च प्रकिदते च नमो वत्कीर्तेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्मतेभ्यो नमः आमीवत्केभ्यः द्राप्ते अन्धसस्पते दरिद्रन्नीललोहित येषां पुरुषाणां पशूनां मा वेर्मारोमो येषां किञ्चनाममतम् या ते रुद्रशिवा तनु शिवा विश्वाः पेषजी शिवा रुद्रस्य पेषजी तयानो नृपजीवसे इमागं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रपरामहे मतिं यथा नश्यमसस्निपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं दृढानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्चं च योश्चमनुराय जे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्धकं मान उक्षन्तमुतमान उक्षितं मानो वदी